वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः शीर्षाम्याप्याश्रमः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तक्षीक्षाध्यायः सह नौ यशः सह नौ ब्रह्मवर्चसम् अदागस्वगुञ्जिताय उपनिषदन्याख्यास्यामः पञ्चस्वविकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासगुञ्जिता इत्यासक्षते अनादिलोकम् पृथिवीपूर्वरूपम् द्यौरुत्तररूपम् आकाशः सन्धिः वायुः सन्धानम् इत्यदिलोकम् अथादिज्योतिषम् अन्यत्पूर्वरूपम् आदित्य उत्तररूपम् आपः सन्धिः वैद्युतः सन्धानम् इत्यदिज्योतिषम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्येवादुत्तररूपम् विद्या सन्धिः प्रवचनरूपं सन्धानम् इत्यदिविद्यम् अथादिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननरूपं सन्धानम् इत्यदिप्रजम् अथाध्यात्मम् अधराघणपूर्वरूपम् उत्तराघणोत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति महासगुञ्जिताः यदेवमेतामहासगुञ्जिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यः छन्दसा वृषभो विष्णुरूपः छन्दोभ्यो छन्दः सम्भवोः समेन्द्रो वेदय
अग्नौ प्रतिष्ठति भुव इति वायो सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिः वाक्पतिः चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एकत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मनहानन्दं शान्तिसमृद्धमगतम् इति प्राचीनयोग्योपास्म पृथिव्यन्तरिक्षं द्यौतिसर्वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अनाद्यात्मम् प्राणो व्यानो वानरुदानः समानः चक्षुश्रोत्रं मनो वाग् तत्सर्वमाहुं सत्कृत्नावास्ति मध्या एतदतिरायचिरवोचते पान्तं वा इदगुं सर्वं पान्तेनैव पान्तं शृणोतीति ओमिति ब्रह्म ओमिति इदं सर्वम् ओमित्येतदसंविति आत्मवाक्यो श्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओमिति सोमिति शस्त्राणि सपुंसन्ति ओमित्यग्भ्यो प्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमिति अग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नाः ब्रह्मवानीति ब्रह्मैवोपवाप्नोति हृदं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तमस्य स्वाध्याय प्रवचने च तमस्य स्वाध्याय प्रवचने च समस्य स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिशयं च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च स्वाध्याय प्रवचने च स्वाध्याय स्वाध्याय प्रवचने च सत्यमिति सत्यवचारादीनाः तमैति तमो नित्यपौरुषेयिति आय प्रवचने देवेति नामो मोद्धर्यः कर्तितवः अहं वृक्षस्य रेरिव कीर्तिर्विषङ्गरेरिव ऊर्ध्वपवित्रो वाजिनीव्रस्रमदमस्मि जगन्पुंसवक्षसं सुमेधा अमृतोक्षितः इति कृष्णतो वेदानुवचनं वेदमनाचार्यो देवादिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियङ्गनमागृत्य प्रजातन्त्रमाभ्यवत्सेत्सि सत्पदान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं बुद्धैर्न प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवविदुकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्स्यानि कर्माणि तानि शेषितव्यानि नोहितराणि यान्यस्माकं सुचरितानि तानि त्रयोपास्यानि नोहितराणि एकेतास्मजायं श्रियादेयं प्रियादेयं संयादेयं संविदादेयं अदयति धर्मविधिस्वावादित्यविधिस्वाभास्यात् एकत्र ब्राह्मणाः सम्मर्षिणः युक्ता अयुक्ताः अयोक्षा धर्मनामास्यो यदा तन्त्रवर्तेरन् तदा तन्त्रवर्तेराः तदाभ्याख्यादेशो एकत्र ब्राह्मणः एष आदेशः एष उपदेशः एष वेदोपनिषदे एतदनुशासनम् एवमुपासितव्यम् एवमुपैतदुपास्यम् सन्नो मित्रः संवरुणः सन्नो
वर्तन्यमाम् तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं युगमवादिशं सत्यमवादिशं कर्ममावीर तद्वक्तारमावीर आवीर वक्तारम् ॐ शान्ति शान्ति शान्तिः सहतो सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः वाक्यज्ञानाक्षितो देव प्रियतां मे जनार्दनः शीलार्दन प्रियता वेदाः शक्यलानि यावन्ति भक्तानि भावे देवे बुद्धेः भावे